यज्ञश्चलोकादवताज्ञनान्तात् फलोगणात्रोदवसादहीन्द्रः द्वैपायनौ भगवान् प्रबोधात् बुद्धस्तुपाखण्डगणात् प्रमादात् कल्कि कलेकालमलात् प्रपातु धर्मागनायो रुद्रतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्दासङ्गमवात् वेणुः नारायणः देवो परान्धे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे श्रीकेशवतार्धरात्रे निशीतये कोवतु पद्मनाभा श्रीवत्सधामा पररात्रैषा प्रत्योषयीशोचिदरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलदिगमनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्तग्निदन्तग्नरिसैन्यमाशु कक्षं यतावात् सकाहुकासः गदेश निस्पर्शन विस्फुलिङ्गे निष्पिण्ड निष्पिण्ड्यजितं प्रियासि कूष्माण्डवैनायकरक्षरक्षो ग्रहभूतग्रहाश्चूर्णयचूर्णयारि त्वं यातु धाना प्रथमपेतमात्री निशाच विप्रग्रहघोरदृष्टिं नगेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि गम्यन् त्वं दिग्मधामाधाराशिवरारिसैन्य मीशप्रियुक्तो मम छिन्दछिन्दि चक्षुंसि चर्मश्छतचन्द्रच्छादय द्विषामघोनां हरपापचक्षुषाम् यन्नो भयं गृहेभ्यो भूतेतुभ्यो नृभ्येव च सरीसृपेभ्यो दर्शृभ्यो भूतेभ्यो होमेव च सर्वाणि एतानि भगवान्नामरूपास्तुकीर्तना प्रयान्तु संशयं सद्यो येना श्रेया प्रदीपका गर्भो भगवान् स्तोत्रस्थो वच्छन्दो मया प्रभो रक्षतु वशेषगच्छ्रेभ्यो विश्वक्सेनस्य वाहनम् सर्वापदभ्यो हरेर्नाम रूपयानायुधानिता बुद्धीन्द्रियमणा प्राणान् पातु पार्षदभूषण यदा हि भगवानेवावस्तासदगच्छयत्सत्यानेनेनेनेनेना सर्वे यान्तुना समुपद्रवायते कात्म्यानुभावानां विकल्परहिता स्वयं भूषणायुधलिङ्गाख्यादत्ते शक्ति सुमायया तेनैव सत्यमानेना सर्वज्ञो भगवान् हरि पातु सर्वैः स्वरूपैर्ना सदा सर्वत्र वर्ग सर्वगः विदिच्छुदिच्छुर्ध्वमदासमन्तादन्तर्हि भगवान् नारसिंह प्रहापयन् लोकवयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मदवन्निगमाख्यातं वर्मनारायणात्मकं विजस्येष्यञ्जसायेन दंशितोऽसुरयूतपान् एतत्त्वारयमाणस्तो यं यं पश्यति चक्षुषा तथा वा संस्मृते सद्यः साधुसात्सपि मुच्यते न तु कश्चित् वयं तस्य विद्यां धारयतो भवेत् इमां मा विद्यां वरा कश्चित् कौशिको धारयन्द्विजः योगधारणया स्वाङ्गं जहौ समर्धन्मणि तस्योपरि विमानेना गन्धर्वोपतिरेकदा ये उचित्रधा स्त्रीभिर्वृतो यत्र दुजक्षयः गगनान् व्यपतत् सद्यः स विमानो ह्यवाक्षिरा स बालखिल्यवचनादस्तीन्यादाय विस्मिता प्रार्थिपादी सरस्वत्यां स्नात्वा धाम सुबन्मगान् श्रीशुकुरुवाच य इदं शृणुयात् काले यो धारयति चाकता तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतो त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृदेषु राम श्रीमद्भागवते षष्ठस्कन्धे नारायण वर्मकवचम् श्रीभगवान् सदाशिवार्पणमस्तु श्रीमहामृत्युञ्जयदेवतार्पणमस्तु ॐ नमः शिवाय